श्रीयन्त्रोद्धारक हनुमानस्तोत्रम् नमामि दूतं रामस्य शुकदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं नानारत्नसमायुक्त कुण्डलादिविराजितं द्वातिस्मलक्षणोपेतं स्वर्णपीठविराजितं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते नानादिशगतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठेत् नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरं खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकध्रुवम् नमामि दूतं रामस्य शुकदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं नानारत्नसमायुक्त कुण्डलादिविराजितं द्वातिस्मलक्षणोपेतं स्वर्णपीठविराजितं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते नानादिशगतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठेत् नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरं खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकध्रुवम् नमामि दूतं रामस्य शुकदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं नानारत्नसमायुक्त कुण्डलादिविराजितं द्वातिस्मलक्षणोपेतं स्वर्णपीठविराजितं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते नानादिशगतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठेत् नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरं खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकध्रुवम् नमामि दूतं रामस्य शुकदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं नानारत्नसमायुक्त कुण्डलादिविराजितं द्वातिस्मलक्षणोपेतं स्वर्णपीठविराजितं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते नानादिशगतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं
हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठेत् नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरं खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकध्रुवम् नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं नानारत्नसमायुक्तकुण्डलादिविराजितं द्वातिस्मलक्षणोपेतं स्वर्णपीठविराजितं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठेत् नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरं खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकध्रुवम् नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं नानारत्नसमायुक्तकुण्डलादिविराजितं द्वातिस्मलक्षणोपेतं स्वर्णपीठविराजितं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठेत् नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरं खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकध्रुवम् नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं नानारत्नसमायुक्तकुण्डलादिविराजितं द्वातिस्मलक्षणोपेतं स्वर्णपीठविराजितं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठेत् नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरं खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकध्रुवम् नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं
नानारत्नसमायुक्तकुण्डलादिविराजितं द्वातिस्मलक्षणोपेतं स्वर्णपीठविराजितं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठेत् नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरं खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकध्रुवम् नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं नानारत्नसमायुक्तकुण्डलादिविराजितं द्वातिस्मलक्षणोपेतं स्वर्णपीठविराजितं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठेत् नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरं खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकध्रुवम् नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं नानारत्नसमायुक्तकुण्डलादिविराजितं द्वातिस्मलक्षणोपेतं स्वर्णपीठविराजितं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठेत् नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरं खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकध्रुवम् नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं नानारत्नसमायुक्तकुण्डलादिविराजितं द्वातिस्मलक्षणोपेतं स्वर्णपीठविराजितं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठेत् नित्यं स्तोत्रं भक्त्या द्विजोत्तमः
वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरं खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकध्रुवम्।